परिभवग्नमभीष्टदोहं तीर्थास्पदं शिवविरञ्चिनुतं शरण्यं धृत्यार्तिहं प्रणतपालभवाब्धिपोतं वन्दे महापुरुषते चरणारविन्दं वन्दे महापुरुषते चरणारविन्दम्। वेदस्तुतेः अध्यायस्य 17 यः श्लोकः तस्य पूर्वार्धस्य विषये गतदिने किमपि प्रतिपादितं यत्र पूर्वार्धे उक्तं वर्तते यदि भगवतः भक्ताः भवन्ति जीवाः तदा ते वस्तुतः जीवन्ति सफलं सानन्दं जीवनं यापयन्ति, किन्तु ये भगवत भक्ता न विद्यन्ते ते निष्फलं दुःखमयं जीवनं यापयन्ति। ते तथैव श्वासं गृह्णन्ति त्यजन्ति च यथा धृतयः भस्त्राः वायुं गृह्णन्ति त्यजन्ति भस्त्रावत् ते निष्फलश्वासाः जीवाः। भगवतः अनुग्रहं विना महदहमादयः ये पदार्थाः ते अर्थं काममपि च पुरुषार्थं साधयितुं न समर्थाः भवन्ति इति प्रतिपादितम्। महदहमादयोण्डमसृजन् यदनुग्रहतः यस्य अनुग्रहात् यस्य प्रवेशात् एते महदादयः पदार्थाः समष्टिरूपम् अंडं व्यष्टिरूपं च अंडं शरीरं सृष्टवन्तः। अग्रे उत्तरार्धे उच्यते अत्र श्रीधर स्वामी वदति यत् यस्यानुप्रवेशेन लब्धसामर्थ्याः सन्तः अंडं देहं समष्टि व्यष्टि रूपं सृष्टवन्तः स एव चैतन्य रूपः परमात्मा समष्टि देहे व्यष्टि देहे च प्रविश्य तम समष्टि देहं व्यष्टि देहं च चेतनं करोति चेतयते। समष्टि देह भवेत् अथवा व्यष्टि देहः अत्र विशुद्धस्य
परमतत्त्वस्य बोधनाय पंचकोशाः कल्पिताः सन्ति। अत्र पंचसु कोशेषु प्रविष्टः चैतन्यरूपः परमात्मा तत्तदाकारः शरीराकारः विज्ञानाकारः इत्यादि रूपेण भासते प्रतीयते। अतः टीकायां प्रतिपादितं तत्र च पंचापि कोशान् अन्नमयादीन् आविश्य तत्तदाकारः सन् यः चेतयते, यः परमात्मा अन्नमयादिषु प्रविश्य चेतयते स त्वम् असि। अतः त्वम् इति कर्तृपदं वर्तते। त्वम् चैतन्यरूपः चिदेकरसः परमात्मा असि। कीदृशः असि तर्हि वदति पुरुषविधः। अत्र पुरुष शब्देन समष्टि व्यष्टि रूपं शरीरं पंचकोशात्मकं शरीरं गृह्यते। पुरुषस्य शरीरस्य विधा इव विधा वर्तते यस्य सः पुरुषविधः। शरीरस्य यः आकारः वर्तते तदाकारः अत्र स प्रतीयते। शरीराकारं स एव गृह्णाति। अतः शरीराकारः सः पुरुषविधः। पुरुष शब्देन समष्टि व्यष्टि रूपं शरीरं गृहीतं। यत्र पंचकोशाः कल्पिताः सन्ति। पुरुषविधः सः अस्ति, पुरुषाकारः सः अस्ति। कुत्र तर्हि उच्यते अन्नमयादिषु। पंचकोशाः कल्पिताः सन्ति विशुद्धस्य आत्मतत्त्वस्य बोधनाय। ते कोशाः भवन्ति तत्र स्थूलं शरीरं। यत् स्थूलं शरीरं पंचीकृतैः भूतैः निष्पन्नम् अन्नस्य परिणाम भूतं वर्तते शरीरम्। अतः अन्नमयः कोशः स्थूलं शरीरम् उच्यते। पंचमहाभूतानि सन्ति। तत्र ब्रह्मांडे स्थितानि यावन्ति तत्त्वानि सन्ति
तत्र सर्वाणि ब्रह्मांडांतर्गतानि तत्वानि पंचीकृतैः भूतैः आकाशादिभिः निष्पन्नानि सन्ति। पंचीकृत भूतैः निष्पन्नं शरीरम् अन्नमयः कोशः वर्तते। कोशः यथा आच्छादयति तथैव अन्नमयादयः एतत् शरीरं परमात्मानं आच्छादयति। तस्मात् कारणात् कोश शब्देन एते भण्यन्ते। अन्नमयः कोशः स्थूलं शरीरम्। अन्नस्य परिणामः पार्थिव प्रधानं शरीरं पृथ्वी प्रधानं शरीरम् इति वक्तुं शक्यते। अन्नं वै पृथिव्या नामधेयम् इत्यपि उच्यते। अतः दृश्यमानं यत् अस्माकं एतत् शरीरं वर्तते पंचीकृतैः आकाशादिभिः निष्पन्नं यदस्ति तत् एतत् स्थूलं शरीरम् अन्नमयः कोशः वर्तते। अस्मिन् अन्नमये कोशे प्रविष्टः स चैतन्यरूपः परमात्मा शरीराकारः प्रतीयते। शरीराकारतां प्राप्तः अत्र वर्तते। पुरुषविधः अन्नमय पुरुषाकारः शरीराकारः अस्ति। अत्र अन्नमयः आदिः येषां तेषु अन्नमयादिषु। अत्र आदिपदेन अन्येपि चत्वारः कोशाः गृह्यन्ते। तो अन्नमयः यदि स्थूलात् सूक्ष्मं प्रति गच्छामः तर्हि अन्नमयः कोशः स्थूलः, ततः सूक्ष्मः वर्तते प्राणमयः कोशः। प्राणमये कोशे पंच प्राणाः आगच्छन्ति एवं कर्मेन्द्रियाणि समायान्ति। पंच प्राणाः प्राणादयः वायवः प्राण व्यान समान उदान प्रभृतयः पंचवायवः ये सन्ति। यथा उक्तं हृदि प्राणः गुदे पानः समानो नाभिमण्डले उदानः कंठदेशे स्यात् व्यानः सर्वशरीरगः। हृदि यः वातः स प्राण वायुः कथ्यते। गुदे यत् वर्तते यः सः अपानः उच्यते। एवं च समानः नाभिमण्डले नाभौ यः वायुः स समानः अस्ति। एवं उदानः यद्वसात् उद्गारः भवति
स उदानः कंठदेशे भवति। व्यानः यः वर्तते स तु सर्वशरीरगः भवति। प्राणे अपगतेपि स वायुः मृतं शरीरं न त्यजति। त एते पंच प्राणा उच्यन्ते। एवं पंच कर्मेन्द्रियाणि यानि सन्ति तानि पंच कर्मेन्द्रियाणि यैः कर्म अस्माभिः क्रियते तत्र हस्तौ कर्मेन्द्रियं, चरणौ पादौ कर्मेन्द्रियं, वागिन्द्रियं, यतः शब्दः उच्चार्यते तर्हि वागिन्द्रियम् अपि कर्मेन्द्रियम् उच्यते। एवं कर्मेन्द्रियद्वयं तत्र अपरं वर्तते गुदः एवं च जननेन्द्रियं। ते एतानि पंच इंद्रियाणि पंच प्राणाश्च प्राणमय कोश इति नाम्ना व्यवह्रियन्ते। प्राणमयः एष कोशः। ततः परं मनोमयः कोशः। मनोमये कोशे मनः संकल्प विकल्पात्मकं मनः आगच्छति। एवं च पंच ज्ञानेन्द्रियाणि आगच्छन्ति। पंच ज्ञानेन्द्रियाणि श्रोत्रेन्द्रियं यस्मात् श्रवणं भवति, येन इन्द्रियेण शब्दः गृह्यते। चक्षुरिन्द्रियं येन रूपं गृह्यते, येन रूपस्य ज्ञानं भवति। त्वगिन्द्रियं येन स्पर्शस्य ज्ञानं भवति, यत् इदं वस्तु कोमलं वर्तते अथवा इदं वस्तु कठिनं वर्तते, तो त्वगिन्द्रियं वर्तते। घ्राणेन्द्रियं वर्तते, येन इन्द्रियेण गन्धस्य ग्रहणं भवति। पुनः रसनेन्द्रियं वर्तते, येन रसस्य ज्ञानं भवति। अयं रसः मधुरः वर्तते, तिक्तः कटुः अम्लः वा वर्तते। तो यैः इंद्रियैः शब्द रूप रस गंधस्पर्शाणां प्रत्यक्षं भवति, तानि इंद्रियाणि ज्ञानेन्द्रियाणि उच्यन्ते। और तत्र मनः वर्तते। तो मनः सहितानि पंच ज्ञानेन्द्रियाणि अत्र मनोमय कोश शब्देन अभिहितानि सन्ति। ततः वर्तते विज्ञानमयः कोशः। अयं विज्ञानमयः कोशः अस्ति। तत्र कोशे बुद्धेः प्राधान्यं वर्तते। बुद्धिः ज्ञानेन्द्रियं च पंच ज्ञानेन्द्रियाणि बुद्धिसहितानि। बुद्धिसहितानि पंच ज्ञानेन्द्रियाणि विज्ञानमय कोश शब्देन उच्यन्ते। ततः वर्तते आनंदमयः कोशः।
यह कोशः अज्ञान शब्देन उच्यते। निद्रा यदा भवति तन्निद्रायां वयं सर्वे आनंदमये कोशे तिष्ठामः। अतः अज्ञानं यदस्ति कारण शरीरं यदस्ति तत् उच्यते आनंदमयः कोशः। आनंद प्रचुरः कोशः मयट् प्रत्ययः प्राचुर्ये वर्तते आनंदमयः कोशः। एवं विज्ञानमयः कोशः मनोमयः कोशः प्राणमयः कोशश्च एतत् कोशत्रयं सूक्ष्म शरीरम् अपि उच्यते। एतत् सूक्ष्म शरीरम् अपंचीकृतैः भूतैः समुत्पन्नम् अस्ति। अतएव अध्यात्म रामायणे रामगीतायाम् उक्तं सूक्ष्मं मनो बुद्धिदशेन्द्रियैर्युतं प्राणैरपंचीकृतभूत संभवम्। अन्नमयः कोशस्तु पंचीकृतभूत संपन्नः किंतु प्राणमयः मनोमयः विज्ञानमयश्च एते कोशाः अपंचीकृतैः भूतैः उत्पन्नाः। ततः परम अंतिमः कोशः अज्ञानरूपः। अज्ञानपदम् अत्र ज्ञान विरोधी एकं तत्त्वं वर्तते अविद्या यदुच्यते। अज्ञानम् अपि समष्टि व्यष्टि भेदेन नाना भवति। अतः समष्टि अज्ञानं यद् भवति तेन उपहितं तेन परिच्छिन्नं यत् चैतन्यं भवति स ईश्वरः भवति। किंतु व्यष्टि रूपं यत् अज्ञानम् अस्ति तेन उपहितं चैतन्यं जीवः उच्यते। अज्ञानं वर्तते आनंदमयः कोशः। अतः अत्र श्लोके वदति अन्नमयादिषु त्वम् अन्नमयादिषु पुरुषविधः पुरुषाकारः अन्नमयाकारः प्राणमयाकारः मनोमयाकारः विज्ञानमयाकारः एवं च आनंदमयाकारः प्रतीयसे। एते पंचापि कोशाः भवता प्रविश्य स्वचैतन्यरसेन चेतनी क्रियन्ते। अतः त्वम् असि कीदृशः असि पुरुषविधः कुत्र तो अन्नमयादिषु। जह त्वम् अन्नमयादिषु कोशेषु पुरुषविधः अन्नमयाद्याकारः प्रतीयसे। पुनः अत्र भगवान प्रष्टुमिच्छति अहम यदि चिदेकरसः तर्हि अन्नमयाद्याकारताम् अहम कथम आपन्नः अन्नमयाद्याकारताम् अहम कथम प्राप्तः
तर्हि उत्तरं दीयते अत्र अन्नमयादिषु यः त्वम् अन्वयः असि अन्वितः असि। अत्र अन्वय शब्दः कर्तृबोधकः। यः अन्वेति सोऽन्वयः। अतएव स्वामिना लिखितं ननु चिदेकरसस्य कथं तत्तदाकारता अतः याः अन्वयोत्रेति। अत्र येषु अन्नमयादिषु अन्वेति संबध्यते इति अन्वयः अतः तत्तदाकारता। भवान् अन्नमयादिषु अन्वितः संबद्धः वर्तते, तस्मात् कारणात् त्वम् अन्नमयाद्याकारः भवसि। अन्नमयादि रूपेण त्वं प्रतीयसे इति अत्र अन्वयः। पुनः प्रश्नः यत् यदि अन्नमयादिषु मम संबंधः जातः तर्हि भवत्यः श्रुतयः कथं मां प्रतिपादयन्ति यत् असंगो ह्ययं पुरुषः। अयं पुरुषः परमात्मा असंगः संगरहितः संबंधरहितः वर्तते। भवत्यः एव प्रतिपादयन्ति यत् मम अन्नमयादिषु संबंधः वर्तते। पुनः भवत्यः एव विरुद्धं प्रतिपादयन्ति यत् असंगः त्वम् असि। एवं तर्हि सत्यत्वम् असंगत्वं च कथम् इति प्रश्नः यः वर्तते। तत्र उत्तरं वदति, उत्तरं प्रतिपादयन्ति श्रुतयः। भवान् अन्नमयादिषु एव अन्वितः नास्ति, ततः अपि चरमः वर्तसे। त्वम् अन्नमयादयः ये एते विराजन्ते तत्रैव भवान् नास्ति, ततः भिन्नः त्वम् असि। चरमः त्वम् असि। कि वयं श्रुतयः प्रतिपादयामः कि अन्नमयादिषु भवतः अन्वयः अस्ति, किन्तु यदि तत्रैव भवतः स्थितिः स्यात् तदा तु भवतः असंगता असंबद्धता अस्माभिः प्रतिपादिता उचिता न भवेत्। अन्नमयादि कोशेभ्यः अपि चरमः परः भवान् असि। अतएव वयं श्रुतयः वदामः ब्रह्मपुच्छं प्रतिष्ठा। अत्र ब्रह्मजः भवान् परमात्मा वर्तते, स पुच्छं प्रतिष्ठा सर्वेषाम् आधारः। एषाम् अन्नमयादि कोशानामपि भवान् आधारः। अतः
त्वं चरमः वर्तते अन्नादिभ्यः अपि अन्नम् आरभ्य आनंदम यावत् ततः अपि परः भवान् विद्यते। अतः अन्नमयादिषु भवतः अन्वये सत्यपि असंगत्वं यत् भवतः वर्तते तत् न विरुध्यते। त्वम् आधारः येषां कोशानाम् असि, किंच त्वं सदसतः परं स्थूलात् सूक्ष्माच्च परं तत्त्वं यत् भवति, येषु यत् अवशेषं भवति, अवशिष्यमानं भवति, यच्च ऋतं सत्यं भवति, तत् परं तत्त्वं त्वमसि। यदा एते कोशाः न भवन्ति तदापि भवान् तिष्ठति, तदापि त्वदीया सत्ता वर्तते। अतः भवतः असंगता अस्माभिः प्रतिपाद्यते। अतएव श्रीधरस्वामिना उक्तम् अन्नमयादिषु उपदिश्यमानेषु यः चरमः ब्रह्मपुच्छं प्रतिष्ठा इति पुच्छत्वेन उक्तः स त्वम्। पुच्छत्वेन अत्र पुच्छ शब्दस्य अर्थः कृतः वर्तते सर्वाधारत्वेन त्वम् असि इति संबंधः। पुनः प्रश्नः जातः ननु तथापि अन्नमयादिषु अन्वितत्वेपि असंगत्वस्य व्याहतिः एव विरोधः एव स्यात्। अतः तत्र प्रतिपादितं सदसतः परं त्वं। त्वं सतः असतश्च, सतः स्थूलात्, सतः सूक्ष्मात्, असतः स्थूलाच्च परं वर्तसे, यत् येषु अवशेषं भवति। अन्नमयादिषु पंचसु कोशेषु विलीनेषु यत् अवशेषं भवति तदेव त्वं परं तत्त्वं वर्तसे। अतः असंगता भवतः अस्माभिः उक्ता विरुद्धा नास्ति। यदा किंचिदपि न भवति तदा भवान् एव असंगः तिष्ठति। एवं अस्य पद्यस्य तात्पर्यं जातं भगवद्भक्तानामेव जीवनं सफलं वर्तते, तदभक्तानां निष्फलं वर्तते। कामादयः पुरुषार्थाः अपि महदादीनि तत्त्वानि भवतः एव अनुग्रहेण साधयितुं शक्नुवन्ति। भवान् अन्नमयादिषु पंचसु कोशेषु अन्नमयादि रूपेण प्रतीयते। अन्नमयाद्याकारतां दधाति, अतः पुरुषाकारः अपि भवान् भवति।
अन्नमयादिषु तत्वे कोशेषु विलीनेषु एवं च अन्यानि यावन्ति तत्वानि सत्पदेन वाच्यानि सूक्ष्मानि कारणभूतानि तत्वानि सन्ति एवं च असत्पदेन कार्यभूतानि स्थूलानि यानि तत्वानि सन्ति ततः अपि परम त्वमसि येषु पंचमकोशेषु भवानेव अवशेषं त्वमेव अवशिष्टः भवसि त्वमेव वस्तुतः ऋतं सत्यम् असि इति श्रीधरस्वामिनः यः अयं श्रीधरस्वामिनः या इयं टीका वर्तते भावार्थ दीपिका तत्र यः वर्तते भावः स अत्र प्रतिपादितः स्थूल सूक्ष्मात् अन्नमयादेः कोशात् व्यतिरिक्तं तत्त्वं त्वं साक्षीभूतम् असि इति। तर्हि प्रश्नः भवति कोशानाम् उपदेशः किमर्थं वर्तते शाखाचन्द्रन्यायेन। यः चन्द्रं द्रष्टुं न प्रभवति तर्हि कस्य स पुरुषः कस्यचित् वृक्षस्य शाखायाः अधः नीयते उच्यते यत् शाखाजा वर्तते स एव चन्द्रः सा एव चन्द्रः वर्तते। यदा तत्र दृष्टिः स्थिरा भवति ततः उच्यते शाखा चन्द्रः नास्ति पुनः उपरि आकाशे पश्य। एवं कृत्वा अरुन्धति न्यायः शाखा चन्द्र न्यायः यः वर्तते तदाधारेण स्थूलात् सूक्ष्मं प्रति बोधयितुम् अत्र पंचकोशानां कल्पना कृता वर्तते इति। अस्य पद्यस्य तात्पर्यं वाक्यार्थः अद्य मया प्रतिपादितः। धृतयैव श्वसन्त्यशुभृतो यदि तेनुविधा महदहमादयोण्डमसृजन् यदनुग्रहतः पुरुषविधोऽन्वयोऽत्र चरमोन्नमयादिषु यः सदसतः परं त्वमथ यदेष्ववशेषमृतम्। ओम शांति शांति शांति।